इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका सुषमा कुमारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् सः अमेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्पस्य भावनायाः पूर्णरूपेण सम्मानं करोति तथा च भारत अमेरिकादेशयोः सम्बन्धानां सकारात्मक मूल्यांकनं गभीरतया प्रशंसितः। वित्तमन्त्री निर्मला सीतारामणः प्रोक्तवती यत् भारतदेशः रूसदेशतः तैलक्रयणं यथावत् स्थास्यति। एतदर्थं राष्ट्रहितानां संरक्षणं भविष्यति। उत्तराखण्डे चारधाम यात्रा पुनः आरब्धा। गंगोत्री यमुनोत्री तीर्थयात्रा च स्थगिता। अपि च देशे बहुषु क्षेत्रेषु 10 दिवसात्मकीयः गणेशोत्सवः अद्य मूर्ति विसर्जन पुरस्सरं सम्पन्नं सञ्जायते। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् सः अमेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्पस्य भावनायाः पूर्णरूपेण सम्मानं करोति तथा च भारत अमेरिकादेशयोः सम्बन्धानां सकारात्मक मूल्यांकनं गभीरतया प्रशंसितः। एकस्मिन् सोशल मीडिया सन्देशे प्रधानमन्त्री अवदत् यत् भारत अमेरिका सहभागित्वम् अतीव सकारात्मकं दूरदर्शी च अस्ति इति। सः अवदत् यत् द्वयोः देशयोः मध्ये सम्बन्धः वैश्विकस्तरे व्यापकः सामरिकः च अस्ति इति। गतरात्रौ वाशिंग्टन नगरे वार्ताहरान् सम्बोधयन् श्री ट्रम्पः अवदत् यत् भारत अमेरिका देशयोः मध्ये विशिष्टः सम्बन्धः अस्ति, किमपि चिन्तयितुं नास्ति इति। सः अकथयत् यत् श्री नरेन्द्रमोदी एकः महान् प्रधानमन्त्री अस्ति, सः सर्वदा तस्य मित्रः भविष्यति इति। इतः पूर्वं ट्रम्पः सोशल मीडिया सन्देशे उक्तवान् यत् अमेरिकादेशः भारतं चीनदेशात् पराजयत इति। आकाशवाण्या सह चर्चायां पूर्वराजदूतः अशोक सज्जनहारः अवदत् यत् आगामिषु दिनेषु अमेरिकादेशेन सह भारतस्य सहभागिता इतोपि सुदृढं, जीवन्तं, गतिशीला च भविष्यति। Relations between India and the United States always been very strong and dynamic, particularly over the last 25 years. Since the time President Clinton came to India in March 2000, there have been ups and downs even during this 25 years, but before that many more. But we have been able to sort them out, we have been able to solve them, and we have been able to take the partnership forward. And this is what Prime Minister Modi has mentioned in response to the message on Truth Social by President Trump, that we are confident that this current hiccup, this current wrinkle on the tariff, we'll be able to resolve it, we'll be able to sort it out, and relationship will get stronger, more dynamic and more vibrant in the days to come. वित्तमन्त्रिणा निर्मला सीतारामणेन प्रोक्तं यत् भारतदेशः रशियादेशतः तैलक्रयणं यथावत् स्थास्यति। एतदर्थं राष्ट्रियहितानां रक्षणं सन्धारयिष्यति। एकया सोशल मीडिया वाहिन्या सह सञ्जाते स्वीये साक्षात्कारे वित्तमन्त्रिणा प्रोक्तं यत् भारतदेशः स्वीय आवश्यकतानां पूर्तये वस्तूनां क्रयणं करिष्यति। वस्तु सेवाकर GST एतस्य नूतनायां व्यवस्थायां वित्तमन्त्रिणा उक्तं यत् एतस्मात् कारणात् नागरिकाणाम् उपभोगे परिष्कारः भविष्यति। It's our decision to buy from the place which suits our needs, whether in terms of rates, logistics, anything. So where we buy our oil from, especially being a big ticket foreign exchange related item, where we pay so much out of our pocket, highest in terms of import, we will have to take a call which suits us best. So we will undoubtedly be buying. विदेशमन्त्री डॉ एस जयशंकरः अद्य अवदत् यत् प्रधानमन्त्री नरेन्द्रमोदी भारत अमेरिका देशयोः मध्ये सहभागित्वम् अत्यन्तं महत्त्वं ददाति। अमेरिकी राष्ट्रपतिं डोनाल्ड ट्रम्पं प्रति प्रधानमन्त्रिणः मोदिनः प्रतिक्रियायाः विषये वार्ताहरैः सह वार्तालापं कुर्वन् डॉ जयशंकरः अवदत् यत् श्रीमोदिनः राष्ट्रपति ट्रम्पेन सह सर्वदा अतीव उत्तमं निजसम्बन्धः वर्तते। सः अवदत् यत् भारतं अमेरिकादेशेन सह सम्बद्धं वर्तते।
I think Prime Minister Modi obviously attaches enormous importance to our partnership with the United States. And where President Trump is concerned, he's always had a very good personal equation with President Trump. But the point is, look, we are engaged, we remain engaged with the United States. संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अकथयत् यत् नेक्स्ट जनरेशन जीएसटी परिष्कारैः मध्यमवर्गस्य कुटुम्बेभ्यः महत्वपूर्णं बहुमूल्यं च उपहारं प्रधानमन्त्रिणा प्रदत्तम् इति। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् श्रीवैष्णवः अवदत् यत् जीएसटी इत्यस्य संशोधित संस्करणे राष्ट्रस्य जीडीपी इत्यस्मिन् प्रायः 20 लक्षकोटि रूप्यकाणां वृद्धिः भविष्यति, येन देशस्य अर्थव्यवस्थायां महती वृद्धिः भविष्यति। माननीय प्रधानमंत्री जी की जो मिडिल क्लास परिवारों के प्रति निष्ठा है, वो निष्ठा समय समय पे हमको दिखाई दी है। कैसे इनकम टैक्स में एक बड़ा सुधार करके 12 लाख रुपए तक की इनकम टैक्स की मध्यम वर्गीय परिवारों को छूट मिली, वैसे ही एक बहुत बड़ा जीएसटी में रिफॉर्म्स करके माननीय प्रधानमंत्री जी ने मिडिल क्लास परिवारों को एक बहुत बड़ी राहत दी है। प्रशासनेन वस्तु सेवाकरेषु परिष्कारानन्तरम् आगामि 22 दिनांकतः उपभोक्तॄणाम् उपयोगि वस्तूनां मूल्यम् अपचयिष्यति। जीएसटी परिषदः अप्रत्यक्ष कर प्रणाली एकस्मिन् 5, 12, 18, 28% चतुःस्तरीय संरचनातः सरलीकृत्य 5, 18% स्तरे परिवर्तितम्। उत्तराखण्ड राज्ये ऋतुमार्गयोः परिष्काराभ्याम् अद्य आरभ्य चारधाम यात्रा पञ्जीकरण प्रक्रिया च पुनः आरब्धा। अवधेयमस्ति यत् गंगोत्री यमुनोत्री तीर्थयात्रां सद्यः एव प्रचण्ड वृष्ट्या स्थगितम् आसीत्, येन क्षेत्रस्य मार्गाः क्षतिग्रस्ताः अभवन्, येन तीर्थयात्रिणां कृते यात्रा असुरक्षितम् अभवत्। मार्गाणां पुनः निर्माणानन्तरम् एतयोः तीर्थयोः यात्रा पुनः आरभ्यते इति अपेक्षते। आवश्यकतानुगुणं यात्रायाः प्रबन्धनस्य अथवा स्थगनस्य अधिकारः मण्डल न्यायाधीशं प्रदत्तः अस्ति। राष्ट्रिय राजधान्यां यमुना नद्याः जलस्तरे न्यूनता आगता, परञ्च नगरे जलाप्लावन सदृशी स्थितिः अधुना अपि वर्तते। जलस्तरं संकटचिह्नात् उपरि एव अस्ति। नवीनतमस्य अद्यतनस्य सूचनानुसारम् ओल्ड रेल ब्रिज इत्यस्य जलस्तरः मापिकानुसारं कतिपयदिनेषु प्रथमवारं जलस्तरे न्यूनता आगता अस्ति। प्रधानमन्त्री नरेन्द्र मोदी परिस्थितिं समीक्षितुं जलाप्लावित राज्यानां भ्रमणं करिष्यति। अवधेयं यत् जम्मू कश्मीर पञ्जाब आदि उत्तरभारतस्य अनेके भागाः अविरामवृष्ट्या भूस्खलनेन आकस्मिक जलाप्लावनेन च गम्भीरतया प्रभाविताः सन्ति। अत्रान्तरे हिमाचलप्रदेशे वृष्ट्याः प्रभावः निरन्तरम् अनुभूयते। तत्र अविरामवृष्ट्या भूस्खलनेन च अनेकेषु स्थानेषु यातायातं प्रभावितम् अस्ति। पञ्जाब राज्ये जलपौरस्थितिः शनैः नियन्त्रणाधीना सञ्जायते। ऋतुविज्ञान विभागेन आगामि दिनद्वयोः अतिवृष्टेः सम्भावना नैव प्रकटितास्ति। अशेषदेशे बहुषु क्षेत्रेषु 10 दिवसात्मकीयः गणेशोत्सवः अद्य मूर्तिविसर्जन पुरस्सरं सुसम्पन्नं सञ्जायते। श्रद्धालवः गणेशचतुर्थ्याः पवित्र दिवसे भगवतः गणेशस्य प्रतिमानां सामूहिकरूपेण मण्डपेषु स्थापयन्ते। अनन्त चतुर्दश्याः च दिवसे बप्पायाः भावपूर्णतया विसर्जनं कुर्वन्ति। इति वार्ताः।